ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिमन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृत्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य उणादिप्रकरणस्य प्रथमपादं पठन्तः स्मः। प्रकरणस्यास्य तत्र तृतीयः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तत्र गते पाठे तावत् विगतपाठे आरब्धस्य फलिपाटि नमिमनिजनां गुक्पटि नाकिदधश्च इत्यस्य सूत्रस्य अवशिष्टानि उदाहरणानि नाकुः, मधु, जतु इत्यादीनि दृष्टानि। ततः वलेर्गुक् च इति सूत्रं पठितं। वलप्राणने इत्यस्मात् धातोः उः प्रत्ययः भवति, गुगागमश्च इति सूत्रस्य अर्थः दृष्टः। ततः शः कित्सन्वच्च शोधनुकरण इत्यस्मात् धातोः उप्रत्ययः भवति, कित्वत् सन्वच्च सम्पद्यते इति तत्र अर्थः पठितः। तत्र शिशुर्बालः, शिशुः इति उदाहरणं साधितं। ततः योद्वे च इति अग्रिमं सूत्रं पठितं। या प्रापणे इति धातोः उः इति प्रत्ययः भवति, धातोः द्वित्वं च भवति। तत्र ययुः अश्वः, अश्वमेधियः इति उदाहरणं साधितं। तदनन्तरं कुर्भ्रश्च इति अग्रिमं सूत्रं पठितं। डुभ्रियधारणपोषणयोः इत्यस्मात् धातोः कुप्रत्ययः भवति, धातोः द्वित्वं च भवति इति सूत्रस्य अर्थः दृष्टः। बभ्रुः इति उदाहरणं साधितं। तत्र चात् अन्यतोऽपि तत्र भवति इति उक्तं। चक्रुः कर्ता, चक्नुर्हन्ता इति तत्र साधितं। ततः पृभिति व्यधि गृधि धृषि हृषिभ्यः इति सूत्रं पठितं। पृभित व्यध गृध धृष अथवा धृष हृष एभ्यः धातुभ्यः कुप्रत्ययः भवति, कर्तृर्थे इति अर्थः सूत्रस्य ज्ञातः। मूले कुः स्यात् इत्युक्तं। पुरुः, विधुः, गृधुः, धृषुः इत्यादीनि उदाहरणानि अत्र क्रमशः साधितानि। ततः कृग्रोरुच्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र टुक्रियकरणे गृशब्दे इति आभ्यां धातुभ्यां कुप्रत्ययः भवति, उदादेशश्च भवति इति अत्र उक्तं। धातोः उदन्तादेशः च भवति इति। करोति इति कुरुः, गृह्णाति इति गुरुः इति तत्र रूपं द्वयम् अथवा उदाहरणद्वयं साधितं। ततः अग्रे अपदुः सुषुस्थः इति अग्रिमं सूत्रं पठितम्। अपदुःसु इत्येतेषु उपपदेषु ष्ठा धातोः नाम ष्ठागतिनिवृत्तौ इति यः धातुः, तस्मात् धातोः कुप्रत्ययः भवति इति अर्थः दृष्टः। तत्र अपष्ठुः, दुष्ठुः, सुष्ठुः इत्यादीनि उदाहरणानि साधितानि। ततः अपष्ठु इत्यादिषु सुषामादिषु च इत्यनेन नाम सुषादिगणे पाठसामर्थ्यात् षत्वं भवति इति तत्र उक्तम्। ततः अस्माभिः अग्रे सूत्रं पठितं। रपेरिच्योपधायाः, रपव्यक्तायां वाचि इत्यस्मात् धातोः कुप्रत्ययः भवति, धातोः उपधायाश्च इदादेशः भवति, रिपुः इति उदाहरणं तत्र पठितम्। तदनन्तरम् अर्जिदृशि कम्यमि पशिबाधां ऋजिपशि तुग्धुग् दीर्घ हकाराश्च इति सूत्रम् अस्माभिः पठितं। ऋज्यादयः ये धातवः वर्तन्ते तेभ्यः कुप्रत्ययः भवति, अपि च यथासङ्ख्यं ऋज्यादयः आदेशाः, तुगादयश्च आगमाः अत्र भवन्ति इति उक्तम्। तत्र क्रमशः ऋजुः, पशुः, कन्तुः, अन्धुः, पांशुः
तालु, नैव पांशु, ततः बाहु इत्यादीनि उदाहरणानि अस्माभिः साधितानि। ततः परं प्रथिमृदिभ्रश्चां सम्प्रसारणं सलोपश्च। प्रथविस्तारे मृदमर्जने भ्रश्चपाके एभ्यः धातुभ्यः कुप्रत्ययः भवति, सम्प्रसारणं च भवति, भृज्यतेः च अत्र सकारादेशः, सकारस्य लोपादेशः भवति इति सूत्रस्य उदाहरणं दृष्टं। सूत्रस्य अर्थः दृष्टः। तत्र क्रमशः पृथुः, मृदुः, भृगुः इत्यादीनि उदाहरणानि च साधितानि। ततः अग्रे अस्माभिः सूत्रं पठितं, पठ्यमानं चास्ति लङ्घिबङ्ह्योर्नलोपश्च इति। अस्य सूत्रस्य अर्थः दृष्टः। लघि इति गत्यर्थकात्, बृहि इति वृद्ध्यर्थकात् च धातोः कुप्रत्ययः भवति। अपि च अत्र इदित्वात् नुमा यः नकारः लब्धः भवति, अथवा इदित्वात् नुम् इति नुम् रूपः यः नकारः लब्धः भवति, तस्य लोपः च अत्र भवति इति सूत्रार्थं पठित्वा तत्र लघुः इति रूपम् अस्माभिः साधितम्। एतत् सूत्रगतं वार्तिकम् अस्माभिः अग्रे इदानीं पठनीयं वर्तते। तद् इदानीम् अग्रे पठिष्यते। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थं प्रवृत्ताः अभूवन्। प्रथिमृदिभ्रश्चां, प्रतिप्रख्याने, मृदमर्दने, भ्रश्जपाके एभ्यः कुप्रत्ययः स्यात्, सम्प्रसारणं च, भ्रश्च धात्वयवसकारस्य लोपश्च इत्यर्थः। सलोप इत्यत्र असम्भवात् भ्रश्च धातावेव अन्वेति। प्रथधातोः कुप्रत्यये सम्प्रसारणे पृथुरिति रूपं भृगुरित्यत्र कुत्वं समर्थयते। ञङ्क्वादित्वादिति लङ्घिवङ्ह्योर्नलोपश्च लघिगतौ बहिवृद्धौ आभ्यां कुप्रत्ययः स्यात्। नकारलोपश्च लघु बहु इति रूपं। लघु इत्यत्र विशेषणः, लघु इत्यत्र विशेषः उच्यमानः वर्तते। अग्रे सः विशेषः पठिष्यते। एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे तत्र तृतीयः पाठः उणादिप्रकरणस्य प्रथमपादस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्य प्रथमपादस्य चतुर्थः पाठः आरब्धः भवति। तत्र अग्रे तत्र वार्तिकम् अधुना पठ्यते अस्माभिः। व्याख्याता अपि पठन्नस्ति, मूले अपि अस्ति, नाम मूले विद्यमानं समग्रमपि वार्तिकं व्याख्याता पठन्नस्ति। तत्र उक्तं वालमूललघ्वलम् अङ्गुलीनां वालोरमापद्यते इति। वालोरत्वमापद्यते, क्षन्तव्यः। वालमूललघ्वलमङ्गुलीनां वालोरत्वम् आपद्यते इति। अर्थः कः वार्तिकस्य? तत्र व्याख्याता कथयति लः इति षष्ठ्यन्तं नाम वार्तिके। सम्यक् कथयति अग्रे अर्थं व्याख्याता। एतदवयवस्य लकारस्य रत्वं वा आपद्यते इत्यर्थः। नाम तत्र वाल, मूल, लघु, अलम् अपि च अङ्गुलिः एतेषां यः लकारः तस्य विकल्पेन रत्वं भवति इति कथयति। तत्र उदाहरणं दीयते। लघु इति शब्दः पूर्वं साधितः एव, सम्यक्। तत्र रत्वम् एतेन वार्तिकेन जाते सति रघु इत्यपि रूपमत्र सिद्धं भवति, रघुः इति, सम्यक्। ततः सूत्रे बृंहि इति धातुः अस्ति खलु, तस्मादपि लङ्घि वङ्ह्योर्नलोपश्च इत्यनेन उप्रत्यये नलोपे च सति
बहु विसर्गे विभक्तिकार्ये कृते बहुः इति रूपं तत्र सिद्धं भवति। समीचीनं। तर्हि वार्तिके अन्ये ये शब्दाः गृहीताः तेषां विकल्पेन लत्वं स्यात् चेत् तर्हि तु आम्, वाल इत्यत्र वार इति जायेत, मूल इत्यत्र मूर इति जायेत, एवं खलु। लघु इत्यत्र रघु इति तु कृतमेव। अलम् इत्यत्र अरम् इति जायेत, अङ्गुली इत्यत्र अङ्गुरि इति जायेत, परन्तु तानि उदाहरणानि अत्र सद्यः न चर्चितानि वर्तन्ते, कदाचित् अग्रे चर्च्येरन्। अस्तु, तर्हि लङ्घिवङ्ह्योर्नलोपश्च इत्यत्र विद्यमानम् उदाहरणद्वयं तु सम्पन्नम्, अतः इदानीं वयम् अग्रिमं सूत्रम् अधुना प्रविशामः। तत्र अग्रे सूत्रं दृश्यते मूले व्याख्यायां च ऊर्णोतेर्नुलोपश्च इत्यस्ति। तत्र ऊर्णोतेः इति पञ्चम्यन्तं भवति, ष्टिपानिर्दिष्टः वर्तते ऊर्णुय इति धातुः, अपि च तत्र ऊर्णुय आच्छादन इति धातुः खलु अयम्, अपि च नुलोपः इति प्रथमान्तं पदं भवति, च इति अव्ययपदं भवति, नोः लोपः नुलोपः इति एवं तत्र विग्रहः कर्तव्यः भवति। प्रकृते कुर्भ्रश्च इत्यस्मात् सूत्रात् तत्र कुः इति अनुवर्तते। समीचीनम्। अतः तत्र व्याख्यातसूत्रार्थं कथयन्नस्ति, ऊर्णुय धातोः कुप्रत्ययः स्यात्, तत्संयोगेन नुकारस्य लोपश्च। कथयति ऊरु इति रूपम्, ऊर्णुय इति, ऊर्णुय इत्येतस्य ऊर्णु इति अवशिष्यते, तस्मात् कुप्रत्ययः। अपि च नु इत्येतस्य अर्थात् नाम तत्र नकारस्य णत्वं जातं भवति, वस्तुतः मूलतः तु सः नु इत्येवमेव भवति शब्दः, तस्य नकारोकारसङ्घातरूपस्य नु इत्येतस्य लोपः भवति, ऊर् उ ऊरु नपुंसकलिङ्गे अस्ति, अतः विभक्तेः अत्र लुक् भवति, ऊरु, यथा मधु इति शब्दः साधितः पूर्वम्। ऊरु अर्थात् सक्थि इति अर्थः मूले उच्यमानः वर्तते। जघनप्रदेशविशेषः शरीरे मांसाधिक्ययुक्तः युक्तस्थानम् अथवा स्थानविशेषः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयम् 31, महति ह्रस्वश्च इति। सम्यक्। अत्र महति इति सप्तम्यन्तं भवति, ह्रस्वः इति प्रथमान्तं भवति, च इति अव्ययं भवति। कुर्भ्रश्च इत्यतः कुः इति अनुवर्तते। ऊर्णोतेर्नुलोपश्च इत्यतः ऊर्णोतेः नुलोपः इति च अनुवर्तते। अतः व्याख्याता कथयति महति विशेष्ये ह्रस्वश्च भवति उरु इति रूपं। सम्यक्। अतः प्रकृते मूले उक्तं खलु उरु महत्, नाम इदम् उरु महत् वर्तते इत्येतस्मिन् अर्थे। अत्र तत्र यथा पूर्वं रूपं साधितं तद्वदेव सर्वापि प्रक्रिया। उ इत्येतस्य ह्रस्वः भवति, अतः उरु इत्यपि समाने अर्थे। तत्र महदर्थाधिक्यम् एकं भवति, अन्यत् सर्वं समानं भवति, अतः उरुः इति रूपं तत्र सिद्धं भवति इति एतावान् विशेषः एतत् सूत्रगतः भवति। अधुना वयम् अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते, श्लिषेः कश्च इत्यस्ति। तत्र श्लिषेः इति पञ्चम्यन्तं भवति, कः इति प्रथमान्तं भवति, च इति तु अव्ययं भवति। तत्र अत्रापि प्रकृतसूत्रं प्रति कुर्भ्रश्च इत्यतः कुः इति अनुवर्तते। मूले तु
तत्र साक्षात् उदाहरणचर्चैव वर्तते। व्याख्याता सूत्रार्थं कथयति। श्लिष आलिङ्गने इत्यस्मात् कुप्रत्ययः न इति धातोः कुप्रत्ययः भवति। अपि च कश्चान्तादेशः नाम तत्र श्लिष इत्येतस्य षकारस्य ककारादेशः भवति इति भावः। उदाह्रियते श्लिकुः इति। तत्र मूले पश्यन्तु, श्लिकुर्भृत्यः इत्युक्तं खलु। उद्यतो ज्योतिश्च, सम्यक्। तत्र आदौ श्लिषुः इति रूपं साधयामः। श्लिष ऊर् अर्थात् कुप्रत्ययः भवति। सः कित् अस्ति, अतः लघुपदगुणः अत्र न भवति इति च इत्यस्य प्रवृत्त्या। अतः श्लिष उ षकारस्य कत्वं श्लिक उ श्लिकु विभक्तिकार्ये कृते श्लिकुः इति रूपं सिद्धं भवति। षस्य कत्वे रूपम् इति कथयति व्याख्याता। अग्रे कथयति श्लिकुरित्यस्य अर्थान्तरमाह उद्यतः ज्योतिश्च इति। एवं खलु। नाम तत्र तादृशं ज्योतिः यत् उद्यतः नैव, अर्थद्वयं भवति। उद्यतः इति पृथक् अर्थः वर्तते, ज्योतिः इति पृथक् अर्थः अत्र वर्तते। उद्यतः नाम प्रकृते उद्युक्तः यः भवति सः, अपि च ज्योतिः इति तु अस्माभिः ज्ञायते एव, अतः सोऽपि अत्र अर्थः भवति इति भावः। अस्तु, ततः अस्मिन् सूत्रे एतावानेव विशेषः वर्तते। अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता। आङ्परयोः इति मूले सूत्रं पश्यामश्चेत् आङ्परयोः खनिषुभ्याण्डिच्च इति दृश्यते सूत्रं। तत्र सूत्रे आङ्परयोः इति इत्यत्र सप्तमी विभक्तेः द्विवचनं भवति। खनिषुभ्याम् इति पञ्चमी विभक्तेः द्विवचनं भवति। डित् इति प्रथमान्तं भवति, च इति च अव्ययं भवति। आङ् च परश्च आङ्परौ, तयोः आङ्परयोः इति इतरेतरयोगद्वन्द्वः भवति। खनिश्च श्रुश्च खनिश्रौ, ताभ्यां खनिश्रुभ्याम् इत्यत्रापि इतरेतरयोगद्वन्द्वः भवति। कुर्भ्रश्च इत्यतः कुः इति अनुवर्तते। समीचीनं। कोऽर्थः व्याख्याता कथयति। आङ्पराभ्यां खनु अवधारणे श्रुहिंसायाम् आभ्यां कुप्रत्ययः स च डिद् भवति। डित्वा टिलोपः। सम्यक्। अत्र यथासङ्ख्यं नियमः नाम आङ् उपसर्गपूर्वकात् परतः खनधातुः चेत् खनधातुः अपेक्षितः, ततः डित् प्रत्ययः भवति। अपि च परधातोः परतः श्रु इति धातुः क्षन्तव्य, पर इति उपसर्गात् परतः श्रु इति धातुः अपेक्षितः, ततः कुप्रत्ययः भवति। तस्य डित्वञ्च निपात्यते, अथवा अतिदिश्यते इति वक्तव्यं, निपात्यते इति न। सम्यक् इति तत्र सूत्रस्य अर्थः भवति। उदाहरणं पश्यामः। आखनति इत्याखुः इति अस्ति खलु। आखुर् इति व्याख्याता कथयति। आङ् उपसर्गपूर्वकात् तत्र खन धातोः कुप्रत्ययः, तस्य डित्वं भवति। डित्तुसामर्थ्यात् अभस्यापटेर्लोपः इति कृत्वा तत्र खन् इत्यत्र विद्यमानस्य अन् इति टेः लोपः भवति। आख् उ, ततः अत्र विभक्तिकार्ये कृते आखुः इति रूपं सिद्धं भवति। सम्यक्। तद् व्याख्याता कथयति आखनति इति भूमिमिति शेषः, मूषकः भवति अर्थः। नाम मूषकस्य नामान्तरं भवति आखुः इति। सम्यक्। मूषको वा मूषिको वा इत्यपि वक्तुं शक्नुमः। अस्तु,
द्वितीयम् उदाहरणं भवति। परं शृणाति इति मूले पश्यन्तु। परं शृणाति इति परशुः। परं नाम अपरं कञ्चन। शत्रुं हिनस्ति इत्यर्थः। तर्हि तत्र शृ धातु नाम परोपसर्गपूर्वकात् शृ धातोः कुप्रत्ययः तस्य डित्वं भवति। डित्वसामर्थ्यात् ऋ इत्येतस्य लोपः भवति। परश् उपरशु विभक्तिकार्ये कृते परशुः इति अत्र उदाहरणं सम्पन्नं भवति। ननु परशु इत्यपि एकः शब्दः श्रूयते। तत्र व्याख्याता अथवा मूलकारः व्याख्याता मूलकारश्च कथयति। व्याख्याता कथयति परशुरित्यत्र व्युत्पत्तिमाह पृषोदरादित्वादिति। मूले उक्तं खलु पृषोदरादित्वात् अकारलोपात् परशुरपि रेफोत्तरवर्तीयः अकारः अस्ति तस्य लोपः सति परशु इत्यपि उदाहरणं तत्र सिद्धं भवति। सम्यक्। परशु इति शब्दः अपि दृश्यते। तत्र परशुशब्दादेव पार्श्वम् इति रूपं खलु वयं साधयामः। अतः तत्र श्रूयमाण परश्वाणस्वक्तव्यः इति वार्तिकम् अस्माभिः पठ्यते। तत्र श्रूयमाणस्य प्रकृतिभूतस्य परशुशब्दस्य व्युत्पत्तेः प्रकाराय प्रकृति नाम सर्वापि व्युत्पत्तिः तथैव, परन्तु अत्र नाम तस्य रेफोत्तरवर्तिनः अकारस्य लोपः अत्र विशिष्यते तावदेव। अर्थः तु स एव परशु इत्येव। सम्यक्। अर्थान्तरमपि स्यात्, कोशः द्रष्टव्यः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च अग्रिमं सूत्रं दृश्यते हरिमितयोर्ध्रुवः इत्यस्ति। तत्र हरिमितयोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। ध्रुवः इति तत्र पञ्चम्यन्तं भवति। हरिश्च मितञ्च हरिमिते तयोः हरिमितयोः इति इतरेतरयोगद्वन्द्वः वर्तते। कुर्भ्रश्च इत्यतः कुः इत्यनुवर्तते। आङ्परयोः खनिषुभ्यां डिच्च इत्यतः डित् इति च अनुवर्तते। समीचीनं। व्याख्याता सूत्रार्थं कथयन्नस्ति। मूले अपि अस्ति। मूले कथयति पश्यन्तु। द्रुगतौ इत्यस्मात् द्रुगतौ अस्मात् हरिमितयोः उपपदयोः कुः सः च डित्। व्याख्याता अपि कथयन्नस्ति। द्रुगतौ इत्यस्मात् धातोः हरिमितयोः उपपदयोः कुप्रत्ययः स्यात् स च डित् भवति। एवं खलु। तर्हि तत्र हरि उपपदे सति द्रुधातोः कुप्रत्यये तत्र हरिद्रुः इति रूपं साध्यते। व्याख्याते हरिद्रुरिति कुप्रत्ययः नाम हरि उपपदे द्रुधातोः कुप्रत्ययः तस्य उ अवशिष्यते। डित्वसामर्थ्यात् द्रु इत्यत्र विद्यमानः यः उकारः तस्य लोपः भवति। हरिद्रु हरिद्रु विभक्तिकार्ये कृते हरिद्रुः इति रूपं सिद्धं भवति। व्याख्याता तदेव कथयन्नस्ति डित्वाट् टिलोपः इति। सम्यक्। मूले उक्तं हरिद्रुर्वृक्षः नाम वृक्षस्य नाम विशेषः भवति हरिद्रुः इति। व्याख्याता अग्रे कथयति मितद्रुरिति चेत्थमेव रूपं नाम मितद्रुः इत्यपि एवमेव रूपं सिद्ध्यति इति भावः। मूले उक्तं मितन्द्रवत् इति मितद्रुः समुद्रः समुद्रस्य नामान्तरं भवति। सम्यक् इति एतावान् विशेषः अत्र वर्तते। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। शते च इति। शते इति सप्तम्यन्तं पदं भवति। च इति तु अव्ययपदं भवति। हरिमितयोर्ध्रुवः इत्यतः ध्रुवः इत्यनुवर्तते। कुर्भ्रश्च इत्यतः कुः इत्यनुवर्तते। आङ्परयोः खनिषुभ्यां डिच् इत्यतः डित् इत्यनुवर्तते। सम्यक्। सूत्रार्थः भवति व्याख्याता कथयति पश्यन्तु। शतशब्दे कुप्रत्ययः नाम शतशब्दे उपपदे पूर्वं गतसूत्रे तु उपपदद्वयं पठितम्। अत्र तु एकमेव उपपदमुच्यमानं वर्तते। कुप्रत्ययः डित्वञ्च तस्य भवति। डित्वा टिलोपः भवति इति तदेव
शतशब्दे चोपपदे द्रुगतौ इत्यस्मात् धातोः कुप्रत्ययः भवति स च डिति इत्यर्थः टिलोपः। सम्यक्। तर्हि तत्र शतधा द्रवति इति शतद्रुः इति। सम्यक्। अतः तत्र शतधा नाम शतेन प्रकारेण तत्र शत इति उपपदे सति द्रुधातोः कुप्रत्ययः भवति डित्वात् उ इत्यस्य लोपः भवति शतद्रु नाम नदीविशेषस्य संज्ञा अपि भवति। वेदे अर्थान्तरे अपि इदं वर्तते नाम शब्दः प्रयुज्यते अथवा अन्येपि शब्दाः अत्र द्रष्टव्याः। ततः अपि च तत्र पूर्वं पाञ्चनदराज्ये नाम पञ्जाबराज्ये वर्तमाने च हिमाचलराज्ये भारतस्य सतलुज् इति नदी श्रूयते। तस्याः प्राक्तनं नाम शतद्रु इति आसीत् इति शतद्रुः इति आसीत् इति केचन कथयन्ति। ऐतिह्यं तु द्रष्टव्यम्। सम्यक्। अग्रे कथयति व्याख्याता द्रुरित्यत्र कथं कुप्रत्ययः केवलात् कुप्रत्ययविधेः कुत्राप्यदृष्टत्वात् इत्यतः बाहुलकादिति मूले उक्तं खलु। बाहुलकात् केवलादपि णादयो बहुलम् इत्युच्यते खलु। अतः बहुलग्रहणसामर्थ्यात् केवलात् द्रुधातोः अपि नाम केवलात् निरुपपदात् धातोः द्रुधातोः अपि अत्र कुप्रत्ययः भवितुमर्हति। द्रवति ऊर्ध्वम् इति द्रुर्वृक्षः शाखा च तद्वान् द्रुमः। अस्तु, तद्वान् नाम द्रुः इति तु साधितं खलु। तद्वान् द्रुमः इति अर्थः कुतः? तत् पूर्वं तद्धितेषु पठितां व्यवस्थां स्मारयन् अस्ति। दुद्रुभ्यां मः इति मत्वर्थीयो मप्रत्ययः इति। द्रुशब्दात् मप्रत्ययः मत्वर्थीयः अस्माभिः पूर्वं पठितः वर्तते। यद्यपि द्रुमः इति अत्रत्यः विषयः नास्ति, अत्रत्यः विषयस्तु द्रुः इत्येव विषयः वर्तते, यस्य च अर्थः वृक्षः इति भवति। शाखा इत्यपि अर्थः भवति। द्वौ अर्थौ भवतः। समीचीनम् इति अयं विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे तत्र सूत्रं दृश्यते मूले व्याख्यायां च। पुनः पठामि। खरुशङ्कुपीयुनीलङ्गुलिगु इति वर्तते। तत्र प्रकृतसूत्रे एकमेव पदं भवति, प्रथमाविभक्तेः एकवचनान्तमिदं वर्तते। समाहारद्वन्द्वः अत्र भवति। खरुश्च शङ्कुश्च पीयुश्च नीलङ्गुश्च लिगु च। खरुशङ्कुपीयुनीलङ्गुलिगु एवं समाहारद्वन्द्वः अत्र भवति। सम्यक्। मूले उक्तं तत्र किं पञ्चैते कुप्रत्ययान्ता निपात्यन्ते। सम्यक्। तत्र व्याख्याता कथयति खनु अवधारणे शकिशङ्कायां पापाने निपूर्वः लगिधः लगिगतौ लगे संगे एदित् धातुः एभ्यः पञ्चभ्यः धातुभ्यः कुप्रत्यये एते निपात्यन्ते। के? ये सूत्रे पठिताः वर्तन्ते। निपातनमेवाह नाम क्व किं निपात्यते इति उच्यते। खनते रेफान्तादेशश्च इति मूले उक्तं। खनते नाम खनतेः ढ्रलोपे पूर्वसदीर्घोणः रोरि इत्यादिकं जातं वर्तते। रोरि ढ्रलोपे पूर्वसदीर्घोणः इत्यादिकं जातं वर्तते। सम्यक्। खनतेः रेफान्तादेशः इति नाम खनधातुः अस्ति, तस्मात् तत्र कुप्रत्ययः रेफान्तादेशः खरुः इति भवति। व्याख्याता कृते नकारस्य रेफे आदेशे खरुरिति रूपं। खरु इत्यस्य अर्थं विवृणोति काम इत्यादिना। मूले पश्यन्तु।
खरुः कामः क्रूरो मूर्खो अश्वश्च एतावन्तः अर्थाः खरु इति शब्दस्य भवन्ति। व्याख्याता कथयति खरुः पतिंवरा कन्या इत्यपि बोध्यं कोशे स्यात् कदाचित् द्रष्टव्यम्। अग्रे कथयति द्वितीयः शब्दः शङ्कु इति शब्दः अस्ति खलु। शङ्कुशब्दं कोशपूर्वकं विवृणोति शङ्कुर्नेति। शङ्कुर्ना कीलशलल्योः एवं खलु। तत्र कीलार्थे शल्यार्थे च कीलशल्ययोः शलल्यमिति न कीलशल्ययोः कीलार्थे शल्यार्थे च शङ्कुशब्दः प्रयुज्यते इति भावः। तदेव अग्रे व्याख्यातः कथयति शङ्कुः कीले गरे शस्त्रे सङ्ख्यापादपभेदयोः यादो भेदे च पापे च स्थाणावपि च दृश्यते। सम्यक् इति विश्वः विश्वकोशे च एते अन्येपि अर्थाः अस्य शब्दस्य उक्ताः वर्तन्ते इति भावः। अग्रे पीयु इति शब्दः अस्ति खलु। पीयुरिति ईत्वं युगागमश्च निपात्यते। मूले उक्तवान् खलु पिबतेः ईत्वं युगागमश्च नाम पाधातोः पापाने इत्यस्मात् धातोः तत्र कुप्रत्ययः अपि च अन्त्यस्य आकारस्य स्थाने ईत्वम् अपि च युगागमः अपि भवति। पी य उ पीयु इति जायते। मूले उक्तं पीयुर्वायसः कालः सुवर्णञ्च इति। वायसः नाम काकः, कालः, सुवर्णः एते च अर्थाः पीयु इति शब्दस्य भवन्ति। सम्यक्। अग्रिमशब्दः दृश्यते तत्र नीलङ्गु इति शब्दः। तत्र मूले कथयति निपूर्वकात् लगि गतौ अस्मात् कुर्नेर्दीर्घश्च नी लग् कु नेः दीर्घः नी लग इदित्वानुमपि भवति। नी लङ्ग् कु नीलङ्ग् उ नीलङ्गु। सम्यक्। मूले कथयति नीलङ्गुः कृमिविशेषः शृगालश्च कीटविशेषस्य नाम अपि च शृगालस्यापि इदन्नाम भवति नीलङ्गुः इति। सम्यक्। ततः व्याख्याता अपि कथयति नीलङ्गुः स्यात् कृमौ पुंसि भंभराल्यान्तु योषिति इति मेदिनीकोशे एवं वर्तते इति भावः। सम्यक्। अग्रे लिगु इति शब्दः अस्ति अन्ते। सम्यक्। तत्र कथयति लगसङ्गे मूले कथयति ततः पूर्वं मूले इतोपि कथयन्नस्ति नीलाङ्गु इति पाठान्तरं तत्र धातोरपि दीर्घः निपातनीयः इति भावः। सम्यक्। अतः अत्र पाठान्तरेणापि इदं सूत्रं दृश्यते इति भावः। अस्तु। अन्तिमः तत्र शब्दः वर्तते लिगु। तत्र किं निपात्यते इति व्याख्याता कथयति लगसङ्गे अस्य अतः इत्थं लगतीति लिगु चित्तं लिगुर्मूर्खः नाम नपुंसकलिङ्गे चेत् चित्तम् इत्यर्थः, पुल्लिङ्गे चेत् मूर्खः इत्यर्थः इति तत्र लिगु इत्येतस्य शब्दस्यापि परिचयः तत्र अस्माभिः प्राप्तः। एतत् सूत्रगतः विशेषः सम्पन्नः। अधुना 37 सूत्रम् अग्रे अस्माभिः पठनीयं वर्तते। तत्र अग्रे सूत्रं भवति मूले व्याख्यायाञ्च सूत्रम् अग्रे दृश्यते मृगैवादयश्च इति अस्ति। सम्यक्। अस्य सूत्रस्य पदच्छेदं पश्यामः। मृगैवादयः इति प्रथमाविभक्तेः बहुवचनान्तं भवति च इति च अव्ययपदं भवति। सम्यक्। तत्र
मृगयुः आदिः येषां ते मृगैवादयः प्रथमाविभक्तेः एकवचनं तत्र बहुवचनान्तं भवति इति उक्तमेव। बहुव्रीहिः अत्र समासः भवति। सम्यक्। तत्र सूत्रार्थः उच्यते, नाम कुप्रत्ययप्रकरणं, कुप्रत्ययप्रसङ्गः अस्ति अत्रापि। मूले कथयति एते कुप्रत्ययान्ता निपात्यन्ते। मृगैवादिगणः कश्चन अत्र विवक्ष्यते शाकटायन ऋषिणा, अतः एते कुप्रत्ययान्तः निपात्यन्ते इत्युच्यते। सम्यक्। यतः शाकटायन रचितानि इमानि सूत्राणि इति अस्ति किल, अतः। व्याख्याता कथयति मृगयुः इत्यादयः शब्दाः कुप्रत्ययान्ताः निपात्यन्ते। मृगयुः देवयुः इत्यादयः उदाहरणानि, इत्यादयः शब्दाः अत्र उदाहरणं भवन्ति इति भावः। मूले उक्तं खलु मृगञ्याति इति मृगयुः व्याधः। तत्र एकः ग इति शब्दः मूले अतिरिक्तः जातः वर्तते, सः तु ततः वारणीयः। सम्यक्। अतः मृगयुर्व्याधः मृगं याति। तर्हि मृग इति उपपदात् या धातोः उप्रत्ययः कुप्रत्ययः, ततः च आतुरोपेटि च इत्यनेन आकारस्य लोपः भवति। मृगय्य मृगयु विभक्तिकार्ये कृते मृगयुः इति रूपं सिद्धं भवति। सम्यक्। देवयुर्धार्मिकः देवं याति इति देवयुः। ततः मित्रयुर्लोकयात्राभिज्ञः, एवं खलु। तत्र मित्रं याति इत्येव यद्यपि अत्रापि विग्रहः कर्तव्यः, परन्तु तत्र किमुच्यमानमस्ति मित्रयुः लोकयात्राभिज्ञः, नाम लोकयात्रायाः अभिज्ञः ज्ञाता। लोकयात्रा इत्यनेन लोकव्यवहारविशेषः विवक्षितः भवति। सम्यक्। आकृतिगणोऽयं मूले उक्तं खलु, नाम अस्य शब्दस्य अस्य गणस्य निश्चिता संख्या शब्दानां न वर्तते। प्रयोगानुसारेण प्रकृते अन्येपि शब्दाः भवितुम् अर्हन्ति। सम्यक्। ततः तेन पाण्डुरित्यादि सिद्धिः, एवं खलु। पीलुशब्दः पाण्डुशब्दः एते दृश्यन्ते, ये अन्ये शब्दाः तेपि अत्र अत्र सिद्ध्यन्ति इति भावः। उप्रत्ययान्ततया अत्र तेषामपि निवेशः अत्र क्रियते। तत्त्वबोधिन्यां कथ्यते तेन पीलप्रतिष्ठम्भे अस्मात् कुः, पीलधातोः कुप्रत्यये पीलु इति सिद्ध्यति। पीलुर्गजे द्रुमे काण्डे परमाणुप्रसूनयोः इति विश्वः। भाट्टास्ति पीलुशब्दस्य वृक्षे आर्यप्रसिद्धिर्गजे तु म्लेच्छप्रसिद्धिः इत्याश्रित्य व्यवजह्रुः। पडिगतु इत्यस्मात् कुः धातोः वृद्धिश्च पाण्डुः, कडिमते कण्डुः, एवं रीत्या अन्येपि शब्दाः ये दृश्यन्ते उकारान्ताः प्रकारान्तरेण न सिद्ध्यमानाः सन्ति, ते अत्र कुप्रत्ययकोटौ स्थापनाय मृग्यवादिगणे अन्तर्भाव्यः इति भावः। इति एतावान् विशेषः अस्मिन् गणे भवति। एवमेव अन्येपि शब्दाः दृश्यन्ते, यथा कुमारयुः, अध्वर्युः, कुहुः इत्यादयः। सम्यक्। प्लाण्डुः, कर्करेटु, करेटु, डमरु। तत्र ग्रन्थान्तरे स्वामी दयानन्दवृत्तिसहितः उणादिकोशः एकः वर्तते, तत्रापि उदाहरणान्तराणि इत्थं दृश्यन्ते। अस्तु। कौमुद्यां प्रकृते तु परिमितानि एव उदाहरणानि दत्तानि।
अन्यानि उदाहरणानि अस्माभिः स्वयमेव मृग्यानि अथवा द्रष्टव्यानि। अस्तु, अग्रिमं सूत्रम् अधुना पश्यामः। कुप्रत्ययप्रसङ्गः एतावता सम्पन्नः। इदानीम् अग्रे उर्च् प्रत्ययः आरप्स्यते। तदर्थम् अग्रिमं सूत्रं पठनीयं वर्तते। तत्र सूत्रं प्रति इङ्गितं करोति व्याख्याता मन्दिवाशी इत्युक्त्वा। मूलसूत्रं पश्यामश्चेत् मन्दिवाशी मथिचति चङ्क्यङ्किभ्य उर्च् इति सूत्रं दृश्यते। सूत्रस्य पदच्छेदः ज्ञेयः। सूत्रे द्वे एव पदे स्तः। मन्दिवाशी मथिचति चङ्किभ्यः इति इतरेतरयोगद्वन्द्वः अत्र भवति। मन्दिश्च वाचि तदेव मन्दिश्च वाशिश्च मथिश्च चतिश्च चङ्किश्च अङ्किश्च मन्दिवाशी मथिचति चङ्ख्यङ्कयः तेभ्यः मन्दिवाशी मथिचति चङ्ख्यङ्किभ्यः। सम्यक्। प्रकृते गतसूत्रेभ्यः किमपि नानुवर्तते। धातोः एव एते प्रत्ययाः भवन्ति इति तु अस्माभिः अष्टाध्याय्यासम्बन्धं संस्थाप्य अत्र सर्वत्रापि अर्थः द्रष्टव्यः। धातोः प्रत्ययः परश्च कुतः उणादयो बहुलम् इति धातोः इति अधिकारे पठितम्। अतः धातोः प्रत्ययः परश्च इति उणादयो बहुलम् इत्यत्र सम्बध्यते इति कृत्वा सर्वस्मिन्नपि उणादिगणे सम्बध्यते। अत एव अत्र विद्यमानाः सर्वे प्रत्ययाः धातोरेव भवन्ति। अतः सर्वे विधयः धातुमादायैव भवन्ति इति भावः। व्याख्याता कथयति मदिस्तुत्यादौ वाश्रुशब्दे मन्थविलोडने चते याचने चङ्क इति सौत्रः धातुः अकिलक्षणे एभ्यः उर्च स्यात्। एभ्यः कर्तृर्थे उर्च इति प्रत्ययो भवति इति भावः। सम्यक्। इति विशेषः। तत्र क्रमशः अग्रे उदाहरणानि कथयति। तत्र कथयति मन्दुरा वाजिशाला। वस्तुतः उदाहरणं किं साधने मन्दुरा इति अस्ति साधने। तत्र मदि धातुः अस्ति इत्युक्तं खलु। इदित्वान्नं भवति मन्द इति जायते। एतेन सूत्रेण उर्च् इति प्रत्ययः भवति। मन्द उर्च उर्ज् उरचः उरा इति अवशिष्यते। मन्दुर स्त्रीत्वे अदन्तलक्षणे टापि सति अजाद्यतष्टापित्यनेन मन्दुरा इति रूपं सिद्धं भवति। किमुक्तं वाजिशाला। अग्रे व्याख्याता कोशपङ्क्तिं कथयन् अस्ति। वाजिशाला तु मन्दुरा इत्यमरः। वाजिः नाम अश्वः इति अर्थः भवति। अतः इति प्रथमम् उदाहरणं। वाश्रुशब्दे इति उक्तं खलु। नाम द्वितीयः इकानिर्दिष्टः धातुः वाशि इति वाश्रुशब्दे। तस्मात् उर्चि वाशुरः इति रूपं भवति। व्याख्याता तत्र मूले उच्यते वाशुरा रात्रिः। वाशुरा वाशिता रात्र्योः इति मेदिनी कोशे एवम् उक्तं वर्तते। अतः रात्रि इति शब्दस्य कृते वयं पर्यायशब्दं वाशुरा इत्यपि प्रयोक्तुं शक्नुमः। सम्यक्। अग्रे मथि इति वर्तते। तत्र मथुरा एवं खलु। धातुः कः प्रकृते मन्थविलोडने इति भवति। सम्यक्। मन्थविलोडने इत्यस्मात् उरचि सति न मन्थविलोडने इति न स्यात्। व्याख्यातः यदुच्यते तर्हि न लोपापत्तिः खलु। अतः प्रकृते मथे इत्यपि धातुः वर्तते विलोडनार्थकः। एवं खलु। अत्र धातोः विषये ईषद् द्रष्टव्यं। धातु
मन्थ इति चेत् तर्हि तत्र न लोपाय अवसरः भवति वा इत्यपि द्रष्टव्यं वर्तते। तत्र परन्तु न भवति अनितां हरोधायाः क्ङितिप्रकत्वम् अपेक्षितं, तत्तु उरुचि नास्ति खलु। सार्वधातुकमपित् तिंशित् सार्वधातुकं तथा ङितोद्भावः अपि अत्र न भवति। अतः प्रकृते मथे इति धातुः यदि स्वीक्रियेत, एदित् इति यः धातुः वर्तते सोऽपि विलोडनार्थकः एव वर्तते। अपि च मथि इति तु हिंसासङ्क्लेशनादिषु अर्थेषु विलोडनार्थे अपि वर्तते। अतः मथे इति धातुः एव अत्र स्वीकर्तुं युक्तः इति चिन्तयामः। अन्यथा न लोपः तत्र कथं साधनीयः इत्यपि विषयः भवति। यद्यपि बाहुलकत्वात् सर्वं भवति, परन्तु तावत् किमर्थम्? अतः साक्षात् मथे इति धातुः अस्ति खलु, एदित्, तमेव स्वीकुर्मः। मथ उर, एदित् अस्ति सः धातुः, मथ उर, उरच मथुर अदन्तलक्षणे टापि सति मथुरा इति रूपं सिद्धं भवति। अग्रे चते याचने, आम्, अत्र एदितमेव स्वीकृतवान् अस्ति, तस्य चत् इति अवशिष्यते। उरुचि सति चतुर्रा विभक्तिकार्ये कृते चतुरः इति रूपं सिद्धं भवति। इदं पुंसि चतुरः, चतुरौ, चतुराः। स्त्रीलिङ्गे अपि भवितुमर्हति, चतुरा, चतुरस्य पत्नी च चतुरी इति किमपि। अस्तु, ततः चङ्क् इति सौत्रः धातुः इत्युक्तं खलु, तस्मात् उरुचि चङ्कुरः इति। कोऽर्थः? रथः अथवा वृक्षार्थे अपि प्रयुज्यते। सम्यक्। अङ्कि, अकिलक्षणे इदित्वान्नं भवति खलु, अङ्कि इत्यस्मात् उरुचि सति अङ्कुरः इति तत्र रूपं सिद्धं भवति। सम्यक्। व्याख्याता कथयति चङ्कुर इति, चङ्कुरः सेन्दने वृक्षे इति मेदिनी, मेदिन्यां वृक्षार्थे अपि अस्ति। रथार्थे सेन्दनं, सेन्दनः नाम रथः, तस्मिन् अर्थे अपि भवत्येव। अस्तु, ततः अग्रे किं कथयति इति पश्यामः। ननु अङ्कूर् इति कथं? नाम दीर्घः ऊकारः यत्र श्रूयते। अनेन उर्चप्रत्यये अङ्कुरशब्दस्य एव साधुत्वादित्याशङ्क्याः खर्जूरादित्वादिति, खर्जूरादित्वात् अङ्कूरोऽपि इति। तत्र खर्जपिञ्जादिभ्यः ऊरोलचौ इत्यस्मात् ऊर्चप्रत्ययः अग्रे पठिष्यते। अतः तस्मिन् गणे अन्तर्भावं कृत्वा अकी धातोः, ततः अत्र ऊरचि सति, न ऊर् इति प्रत्यये सति अङ्कूर् इति शब्दः अपि साधयितुं शक्यते। तत्र खर्जूरादिगणः कदाचित् तद् अग्रे आगच्छति, अग्रे वयं पठिष्यामः। अस्तु, आम्, मूले उक्तमेव खर्जूरादित्वात् अङ्कूरोऽपि। अस्तु, इदानीम् अग्रिमं सूत्रं पठामः। व्याख्यायां मूले च अग्रे सूत्रं दृश्यमानं वर्तते। व्यधे सम्प्रसारणं किच्च इति अस्ति। व्याख्यात्रा इतः पूर्वं पङ्क्तौ किमुक्तं? तेन ऊर्वृते अङ्कुरवृतोऽपि साधुरेव इति भावः। अस्तु, अग्रिमं सूत्रं व्यथेः सम्प्रसारणं किच्च। अत्र व्यथेः इति पञ्चम्यन्तं भवति, सम्प्रसारणम् इति तु प्रथमान्तं भवति, कित् इति प्रथमान्तं भवति, च इति च अव्ययं भवति। समस्तपदमत्र न दृश्यते। अस्तु, आम्, प्रकृते किं किम् अनुवर्तते इति तु द्रष्टव्यम्। तदेव गतसूत्रं यदस्माभिः पठितं
तस्मात् ऊर्च् इति अत्र लभ्यते। मन्दिवाशि मथिच्यति चङ्क्यङ्गिभ्यः इत्यस्मात् ऊर्च् इति न उर्च् इति लभ्यते। समीचीनं। व्याख्याता सूत्रार्थं कथयति। व्यथभयसञ्चलनयोः इत्यस्मात् धातोः ऊर्च् स्यात् स च कित्, तस्य कित्वादिदेशोऽपि अत्र भवति। धातोः सम्प्रसारणं च इत्यपि अस्ति। व्यथधातौ यः यकारः तस्य इकारः इति सम्प्रसारणमपि भवति। विथुर इत्युदाहरणं सम्यक् मूले उक्तं खलु। रक्षसोः, चोरः इत्यपि अर्थः भवति, रक्षः अर्थात् राक्षसः इत्यपि अर्थः विथुरशब्दस्य भवति। तर्हि व्यथ् उर अर्थात् उरच्, सम्प्रसारणं पूर्वरूपं विथ् उर विथुर इति रूपं सिद्धं भवति। अग्रे कथयति। न च अत्र उरचः कित्वविधानेनैव ग्रहीच्या इति धातोः सम्प्रसारणे सिद्धे पृथक् सम्प्रसारणविधानं व्यर्थमिति वाच्यं। ग्रहीजे इति सूत्रे तवर्गचतुर्थान्तव्यधधातोर्ग्रहणात् अस्य च तवर्गद्वितीयान्तत्वेन तेन अप्राप्तेः इति स्पष्टम्। अस्तु, एतावान् विशेषः अस्मिन् सूत्रे भवति। 40 सूत्रम् इदानीम् अग्रे वयं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। मुकुरदर्दुरौ इति सम्यक् प्रकृते निपातनम् अस्ति। मुकुर इति शब्दः, दुर्दुर् इति शब्दश्च, तयोः उरुचप्रत्ययान्तत्वेन निपातनं कृतं वर्तते। मुकुरदुर्दुरौ इति सूत्रे एकमेव पदं भवति, प्रथमाविभक्तेः द्विवचनान्तं भवति, इतरेतरयोगद्वन्द्वश्च अत्र भवति। मुकुरश्च दर्दुरश्च, मुकुरदर्दुरौ इति सम्यक्। तत्र व्याख्याता कथयति। मकिमण्डने दृविदारणित्यनयोः मुकुरु दर्दुर इति निपात्यते। नाम ऊर्जप्रत्ययान्तः शब्दः निपात्यते, शब्दद्वयं ऊर्जप्रत्ययान्तं निपात्यते इत्यर्थः। आद्य ऊर्ज धातोः उपधायाः उकारश्च निपात्यते। नाम मक् उर उपधावर्णः तत्र अकारः भवति, तस्य उकारः अपि निपात्यते। अतः मुकुर कोऽर्थः दर्पणः इति मूले उक्तं खलु। मुकुरः दर्पणः। व्याख्याता ननु एवं कथं मकुर इति। अनेन निपातितस्य उपधायाः उत्वस्य नित्यत्वादित्यतः बाहुलकादिति। मूले उक्तं खलु बाहुलकान् मकुरोऽपि। कथयति बाहुलकाद् उपधायाः उत्वविकल्पः इति भावः। मुकुल इत्यपि शब्दः श्रूयते इति चिन्तयामि अहं। कोशः द्रष्टव्यः, क्वचित् पठित इव भाति शब्दः। मुकुलः अस्ति कोशेषु, कः अर्थः इति चेत् तत्र कुट्मलः इति उच्यमानमस्ति, मकुलः इत्यपि भवति, एवं खलु। परन्तु तत्र मुचेरलः अलप्रत्ययः मुचधातोः उच्यते कोशादिषु। पश्यामः कदाचित् अग्रे तद्विषये उच्यते। अधुना तु मुकुर इत्येव अस्ति, अर्थः भवति दर्पणः इति मूले उक्तमेव। दृधातोर्निपातनमाह धातोर्द्विवचनमित्यादिना। मूले पश्यन्तु दृविदारणे धातोर्द्विवचनम् अभ्यासस्य ऋक् टिलोपश्च, नाम अभ्यासस्य ऋगागमः टिलोपश्च निपात्यते। उदाहरणं किं? दर्दुरः। व्याख्याता कथयति दृधातुर्द्वित्वे गुणे दृ उर अभ्यासस्य उरुदत्वं। व्याख्याता गुणे अभ्यासस्य उरुदत्वे हलादिशेषे अभ्यासस्य ऋक्। अतः दर् उर इति खलु तत्र ऋगागमः। दर् दुर् उक् दर् दर्
दर् अभ्यास गुण एतद् ऋगागमः कृतः खलु। तर्हि दर् दर् उक्, यतः द्वितीयस्य दृधातोः गुणः अपि कृतः खलु अभ्यासात् उत्तरखण्डस्य, अतः तत्र टिलोपः उक्तं खलु, ऋक् टिलोपश्च टिलोपः भवति। दर् द उक् तथा टिलोपः कोच्यमानं वर्तते। अस्तु, क्रमशः गच्छामः। धातोर्द्वित्वे व्याख्यातारं पश्यन्तु। दृधातोर्द्वित्वे गुणे नाम दृ उर गुणः भवति। दृ उर अभ्यासस्य उरदत्वे सम्यक्। दर् उर हलादिशेषे दर् उर अभ्यासस्य ऋक् दर् उर टिलोपेन अर् इत्यस्य अपाहारे दर् द उर सम्यक्। अधुना आगतम् उरचि दर्दुर इति रूपमिति भावः। सम्यक्। दर्दुरशब्दार्थं विवृणन् कोशमाः दर्दुर इति शब्दस्य अर्थं विवृणन् अर्थकथनं कुर्वन् कोशं कथयति। किं दर्दुरस्तोयदे भेक इत्यादिना मूले पश्यन्तु। दर्दुरस्तो यदे भेके वाद्यभाण्डाद्रिभेदयोः दर्दुरा चण्डिकायां स्यात् ग्रामजाले च दर्दुरम् इति विश्वः व्याख्याता कथयति। केचित्तु दृधातोर्गुणो दुगागमश्च उर्चप्रत्ययसंनियोगेन निपात्यते इत्याहुः। निपातनमतभेदः अस्ति केषाञ्चन मते। तदेव कोशद्वयस्य मूले पङ्क्तिद्वयं यदुक्तं वर्तते तेन दर्दुरशब्दस्य अर्थान्तराः। तोयदः नाम मेघः, भेकः नाम मण्डूकः, वाद्यं भाण्डः, अर्द्रिः नाम पर्वतः, एते एतादृशाः अर्थाः बहवः वर्तन्ते अस्य दर्दुरिति शब्दस्य। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते मद्गुरादयश्च इति अस्ति। तत्र मद्गुरादयः इति तत्र प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। च इति अव्ययपदं भवति। तत्र मद्गुरः आदिः येषान्ते मद्गुरादयः, अत्रापि कश्चन गणः विवक्षितः वर्तते ग्रन्थकर्तुः नाम उणादिसूत्रकर्तुः इत्यर्थः। समीचीनं। च इति तु अव्ययपदं भवति। सम्यक्। मूले कथयति उर्जन्ता निपात्यन्ते। मद्गुरादयः केचन शब्दाः ये वर्तन्ते उर्जप्रत्ययान्ताः निपात्यन्ते इति भावः। व्याख्याता कथयति मदीहर्षे बन्धबन्धने कब्रुवर्णे इत्यादयः उर्जप्रत्ययान्ताः निपात्यन्ते इत्यर्थः। सम्यक्। तत्र मद्गुरः इति शब्दः साधनीयः वर्तते। मत्स्य भेदविशेषे मद्गुरु इति शब्दः साध्यते। व्याख्याता कथयति मदीहर्ष इत्यस्मात् उर्च् ईदिधातुः अतः मद् उर। सम्यक्। तत्संनियोगेन गुगागमश्च निपात्यते इति तदेव मूले उक्तं खलु माद्यतेर्गुगु मद्गुरो मत्स्य भेदः इति। सम्यक्। अग्रे अपि अत्र केचन शब्दाः साध्यमानाः सन्ति। तान् शब्दान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
तत्र उणादिप्रकरणस्यास्य प्रथमस्य पादस्य अयं चतुर्थः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।